कालञ्चक्रालेकञ्चकायाः धज्यादयात् गुणो द्रवणाम्बुदाराम् यस्मिन्न किञ्चन विहङ्गविशोषं दुष्कर्म कर्म ममनीय गिरायुदूरं नारायण प्रणयनीय मीनाम्बुवावः अष्टादशतं योगधियादियात्रासुजादिष्टदुरं सुखं नन्ते नृत्यप्रोत्तवलोदरीतीर्थां पुष्टिं परिशेषम् उपस्करस्तरायाः कीर्तेवदेतु घृढद्वयुसुन्दरे धीताकम्बरे शेखरवल्लभेति श्रुतिस्थिति प्रलयकिलेलुसंसदायै तस्यै नमस्त्रिभुवनैकगृहस्त्रोण्ये सुच्ये नमोऽस्तु सुकर्मफलप्रवृत्यै रुच्ये नमोऽस्तु रमणीय गुणान्नवायै सुच्ये नमोऽस्तु वक्त्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभानायै नमोऽस्तु ज्योतिर्भूम्यै नमोऽस्तु सोमांसलोदरायै नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमांशपीठिकायै नमोऽस्तु भूमण्डलमण्डलायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सार्गाय वल्लभायै नमोऽस्तु देव्यै मृगनन्दनायै नमोऽस्तु विष्णो रोद्रासि स्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु काञ्ची कमलेशनायै नमोऽस्तु गोप्ये भुवनप्रसोक्ये नमोऽस्तु देवादिव्रच्युतायै नमोऽस्तु नन्दात्मजवल्लभायै संभक्कराणि सुखेन्द्रियन्दनानि साम्राज्यदानि गुरोर्वाहार्ति द्वन्द्वन्दनानि हर्वज्जनानि महादेवानि सङ्गीतमान्ये स्वर्णांश सोमवासनाविधिः स्वबलस्य सेवकस्य सकलार्थसम्पदः सन्तोषविश्रान्तमानसै स्वां मुरारीं हृदयेश्वरीं भजे सुरजनयने सरोजहस्ते सुरवरां सुगन्धमाल्यशोभे भगवतीरवल्लभे मनोज्ञे त्रिभुवनबोधिगिरप्रसेदमभ्यं दिग्धर्दिविकनककुम्भमुकामसुष्टा सर्वाहिनीमुलराजसफलाङ्गी भ्रातर्नमामि जगदाञ्जननीयमशेषलोकाङ्गुविनूताद्भुत्रीं कमलेमलाचवल्लभेकं करुणापूरसंगिताङ्गि प्रथमं पात्रा मग्रजं दयायाः बिल्वाटुहि मज्जलसस्सर्वजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्भोजः पाणिपद्मां सुवर्णावर्णां रमामि लक्ष्मीं कमलासनपाणिलाटेलिखितामक्षरमुक्तिस्तुसन्तोः परिमाच्य मातरं गृह्णाते धनगद्वारं घासदुःखदोग्र्यम्बोरहं चिन्नगृहं भवत्या कक्षास्थलं वत्रुगृहं मुरारेः कारुण्यदक्कलवय पद्मवासे लीलागृहं मे हरदयारविन्दं स्तवन्ति ये स्तुतिभिरमोभिरं श्रीमयीं त्रिभुवनमातरं रमाङ्गुणादिका गुरुतरभाग्यवाजिनो भवन्ति ते भूयभूतभाविकाशयाः स्वर्णधारा स्तोत्रमिच्छङ्कराचार्यं कृतं सुसञ्चं जपटे नित्यं सकुबेर शमो भवेत् ॐ श्रीवरलक्ष्मीदेवतायै नमः नानाविधपरिमलपत्रपुष्पाक्षतां समर्पयामि धूपमाग्रापयामि ओम नमस्पत्यर्भैर्वीर्नानागन्धैर्संयुतो अग्रेय सर्वदेवानां धूपोऽयं प्रेते गृह्यतां धूर्वसिधूर्वधूर्वं तं धूर्वतं यो अस्मान् धूर्वाणमः धूपमाग्रापयामि राज्यं श्रीवार्तिसंयुक्तं हिरायोषितं प्रियं गृहाण मङ्गलं दीपं त्रिलोक्यं दिविरावः नित्यादीपं रेष्यामि देवाय भवात्मनेन्द्रहिमान् नरकाद्घोरादिव्यज्योतिर्नमोऽस्तु ते साक्षातो प्रज्ञादेवं दर्शयामि धूपदीपानन्तरं शुद्धाचमणीयं समर्पयामि नैवेद्यं 2 ग्लास తీసుకురాపోమ్మా